ఓం శ్రీ జ్ఞాన సరస్వతి నమ అందరికీ నమస్తే సరస్వతీదేవి పుట్టిన నక్షత్రమైన మూలా నక్షత్రం రోజున సరస్వతీదేవి స్తోత్రము చేసినట్లయితే ఆ సరస్వతీదేవి యొక్క సంపూర్ణ అనుగ్రహము కలిగి మనకు జ్ఞానం అనేది పెరుగుతుంది ముఖ్యంగా చదువుకునే విద్యార్థులకు మేధస్సును జ్ఞాపక శక్తిని ఏకాగ్రతను పెంచుతుంది అలాగే విద్యావంతులుగా తీర్చిదిద్ది మంచి ఉద్యోగము అలాగే ఉద్యోగంలో ఉన్నత స్థానాన్ని ప్రసాదిస్తుంది అంతటి పవిత్రమైనది శక్తివంతమైనది జ్ఞానవంతమైనది దేవి స్తోత్రం దేవి స్తోత్రం యా కుందేందు या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या देवै सदा पूजिता सा मां पातु सरस्वती भगवती निश्शेषजाड्यपहा धोभिरुक्ता चतुर्भिः स्फटिकमणिनिभिरक्षमालां दधाना हस्तैनैकेन पद्मं शितमपि च सुखं पुस्तकं चापरेण भाषाकुन्देन्दुशिङ्गस्फटिकमणिनिभा समाना सामेवाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना सुरासुरै सेवितपादपङ्कजाकरे विराजकमनीयपुस्तका विरुञ्चिपत्नी कमलासनस्थिता सरस्वती नृत्य तो वाचि मी सदा सरस्वती सरसिजके सरप्रभा, तपस्विनी शितकमलासन प्रिया घनस्तनी मनस्विनी भवत वर सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः शांतरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मे नमो नम ब्रह्मे चतुर्हस्ते सर्वसिद्धे नमो नम मुक्तालंकृतसर्वांगे मूलाधारे नमो नम मूलमंत्रस्वूपा मूलशक्ते नमो नमः मनोन्मनि महाभोगे वागीश्वरे नमो नमः वाङ्मयी वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोष विरचिन्ये गुणदीप्ते नमो नमः सर्वज्ञाने सदानंदे सर्वरूपे नमो नमः संपन्नाये कुमार्ये च सर्वज्ञेते नमो नम योगा योगानंदे नमो नमः दिव्य ज्ञान दिव्य मूर्ते नमो नमः अर्धचंद्र जे चंद्रबिमे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अनुरूपे महारूपे विश्वरूपे नमो नमः अनिमाद्यष्टसिद्धायै आनन्दायै नमो नमः ज्ञान विज्ञान ज्ञानमूर्ते नमो नम नाना, नाना रूपे नमो नमः पद्म पद्मंशाच पद्मरूपे नमो नमः परमेष्टै परमूर्ते नमस्ते पापनाशिनी महादेवे महाकाले महालक्ष्मे नमो नमः ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपाली कर्मदीतायै कर्मदायै नमो नमः सायं पते नित्यं क्षन्मा चोरव्याघ्रभयं नास्ति पततां श्रीमतामपि इदं सरस्वतीस्तोत्रम् अगस्त्यमुनिवाचकम् सर्वसिद्धिकरं नृणा सर्वपा प्रणाशनम् इति अगस्त्यमुनि प्रोक्ता श्रीसरस्वतीस्तोत्रम् सम्पूर्णम्